वाल्मीकीय रामायणं बालकांडं अथ षड्विंशः सर्गः। मुनैर्वचनमक्लीवं श्रुत्वा नरवरात्मजः राघवः प्राञ्जलिर्भूत्वा प्रत्युवाच दृढव्रतः। पितुर्वचन निर्देशात् पितुर्वचन गौरवात् वचनं कौशिकस्येति कर्तव्यमविशङ्कया अनुशिष्टस्म्ययोध्यायां गुरुमध्ये महात्मना। पित्रा दशरथेनाहं नावज्ञेयं हि तद्वच सोऽहं पितृवचः श्रुत्वा शासनाद् ब्रह्मवादिनः करिष्यामि न संदेहस्ताटकावधमुत्तमं गोब्राह्मणहितार्थाय देशस्य च हिताय च तव चैवाप्रमेयस्य वचनं कर्तुमुद्यतः। एवमुक्त्वा धनुर्मध्ये बुद्ध्वा मुष्टिर्मरिन्दमः ज्याघोषमकरोत्तीव्रं दिशः शब्देन नादयन् तेन शब्देन वित्रस्तास्ताटकावनवासिनः। ताटका च सुसंक्रुद्धा तेन शब्देन मोहिता तं शब्दमभिनिध्याय राक्षसी क्रोधमूर्छिता। श्रुत्वा चाभ्यद्रुवत्क्रुद्ध्वा यत्र शब्दो विनिसृतः त्वां दृष्ट्वा राघव क्रुद्ध्वां विकृतां विकृताननां प्रमाणेनातिवृद्धां च लक्ष्मणं शोभ्यभाषत। पश्य लक्ष्मण यक्ष्णीया भैरवं दारुणं वपुः विद्यैरन्दर्शनादस्य भीरूणां हृदयानि च। एतं पश्य दुराधर्षं मायावलसमन्वितां विनिवृत्तं करोम्यद्य ऋतकर्णाग्रनासिकां न झो नामुत्सहे हन्तुं स्त्रीस्वभावेन रक्षितां वीर्यं चास्य गतिं चैव हन्यामिति हिमे मतिः। एवं ब्रुब्राणे रामे तु ताटका क्रोधमूर्छिता उद्दम्य बाहुं गर्जन्ति राममेवाव्यधावत। विश्वामित्रस्तु ब्रह्मर्षि हुङ्कारेणाभिवर्ष्यतां स्वस्ति राघवयोरस्तु जयं चैवाभ्यभासत। उद्धुन्वाना रजो घोरं ताटका राघवाबुभौ रजो मेघेन महता मुहूर्तं साव्यमोहयत्। ततो मायां समास्थाय शिलावर्षेण राघवौ अबाकिरत् सुमहता ततश्चुक्रोधो राघव। शिलावर्षं महत्तस्यः शरवर्षेण राघवः प्रतिवार्योपधावत्यः करौ चिच्छेदपत्रिभिः। ततश्छिन्नभुजां श्रान्ता मभ्याशे परिगर्जतिं सौमित्रीरकरोत्क्रुद्ध्वाद् धृतकर्णाग्रनासिकां। कामरूपधरा सा तु कृत्वा रूपाण्यनेकशः अन्तर्धानं गता यक्षी मोहयन्ति स्वमायया। अस्मवर्षं विमुच्यन्ति भैरवं विचचारसा ततस्तावस्मवर्षेण गीर्यमाणौ समन्ततः। दृष्ट्वा गाधीसुतः श्रीमा निदं वचनमब्रवीत् अलं ते घृणया राम पापेशा दुष्टचारिणी यज्ञविघ्नकरी यक्षि पुरा वर्धेत मायया। बध्यतां तावदेवेशा पुरा सन्ध्या प्रवर्तते रक्षांसि सन्ध्याकाले तु दुर्धर्षाणि भवन्ति हि। इत्युक्तः स तु तां यक्षि मश्मवृष्ट्याभिवर्षिणीं दर्शयन् शब्दभेदित्वं ताम्रुरोधो ससायकैः। सारुध्वा बाणजालेन मायाबलसमन्विता अभिदुद्रावकाकुत्स्थं लक्ष्मणं च विनेदुषि। तामापतन्तीं वेगेन विक्रान्तामसनीमिव सरेणो रसिविद्व्याध सापपात ममारच। तां हतां भीमसङ्कासां दृष्ट्वा सुरपतिस्तदा साधु साध्वीति काकुत्स्थं सुराश्चाप्यभिपूजयन् उवाच परमाप्रीतः सहस्राक्षः पुरन्दरः। सुराश्च सर्वे संहृष्टा विश्वामित्रमथाब्रुवन् मुने कौशिकभद्रं ते सेन्द्रः सर्वे मरुद्गणः। तोषितः कर्मज्ञानेन स्नेहं दर्शय राघवे प्रजापतेः कृशाश्वस्य पुत्रान् सत्यपराक्रमान् तपोबलभृतो ब्रह्मन् राघवाय निवेदय। पात्रभूतश्च ते ब्रह्मंस्तवानुगमने रतः कर्तव्यं सुमहत्कर्म सुराणां राजसूनना। एवमुक्त्वा सुरः सर्वे जग्मुरिष्टा विहायसं
विश्वामित्रं पूजयन्तस्ततः संध्या प्रवर्तते। ततो मुनिवरः प्रीतस्ताटकावधतोसितः मूर्ध्निं राममुपाघ्राय इदं वचनमब्रवीत्। इहद्य रजनीं राम वशामा शुभदर्शन, श्वः प्रभाते गमिष्यामस्तदाश्रमपदं मम। विश्वामित्र वचः श्रुत्वा हृष्टो दशरथात्मजः, उबास रजनीं तत्र ताटकाय वने सुखं। मुक्तसापं वनं तच्च तस्मिन्नेव तदाहनि, रमणीयं बिबभ्राज यथा चैत्ररथं वनम्। निहत्य तां यक्ष सुतां स रामः, प्रशस्यमानः सुरसिद्धसङ्गैः। उवास तस्मिन् मुनिना सहैव प्रभातवेलां प्रतिबोध्यमानः। इत्यर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे षड्विंशः सर्गः।